मूर्तये काशजां द्विगुणां मालां कण्ठे सदैव धारये सत्सङ्गं हि समाश्रित्य सत्सङ्गनियमांस्तथा गुरुं ब्रह्मस्वरूपं तु विना न सम्भवेत् भवेत् तत्त्वतो ब्रह्मविद्यायां साक्षात्कारो हि जीवने रोत्तमो निर्विकल्पश्च निश्चयं परमात्मनः न स्वात्मब्रह्मभावोऽपि ब्रह्माक्षरं गुरुं विना नैवाभितत्त्वतो भक्तिं परमानन्दप्रापणं नापि त्रिविधतापानां नाशो ब्रह्म गुरुं विना अतः समाश्रये नित्यं प्रत्यक्षमक्षरं गुरुं सर्वसिद्धिकरं दिव्यं परमात्मानुभावकं सर्वदुर्व्यसनं त्याज्यं सर्वैः सत्सङ्गिनी सदा अनेकरोगदुःखानां कारणं व्यसनं यतः सुरागङ्गाधमालानि यद्यद् भवेत्ति मादकं तद्भक्षयेत् पिबेन्नैव धूम्रपानमभित्यजेत् परित्याज्यं सदा द्यूतं सर्वैः सर्वप्रकारकं त्यक्तं योग्यविचारश्च नारीभिः पुरुषैस्तथा मांसं मत्स्यं तथाण्डानि भक्षयेयुर्न कर्हिचित् पलाण्डुं लशुनं हिन्दुरसत्सङ्गिनो जनाः पातव्यं गालितं पेयं जलं दुग्धादिकं तथा खाद्यं पानमशुद्धं यं गृह्णीयाद्वस्तु तन्नहि चौर्यं न कर्हिचित् कार्यं सत्सङ्गमाश्रिते जनैः धर्मार्थमपि लोकाय चोरकार्यं तु कर्हिचित् नैवान्यस्वामिकं ग्राह्यं तदनुज्ञां विना स्वयं पुष्पफलाद्यपि वस्तु सूक्ष्मचौर्यं तदुच्यते मनुष्याणां पशूनां वा मत्कुणादैः सपक्षिणां येषाञ्चित् जीवजन्तूनां हिंसाकार्या न कर्हिचित् अहिंसा परमो धर्मो हिंसा स्वधर्मरूपिणी श्रुतिस्मृत्यादिशास्त्रेषु स्फुटमेवं प्रकीर्तितम् यागात्मप्यजादीनां निर्दोषाणां हि प्राणिनां हिंसनं नैव कर्तव्यं सत्सङ्गिभिः कदाचन यागादिके च कर्तव्ये सिद्धान्तं साम्प्रदायिकम् अनुसृत्य हि कर्तव्यं हिंसारहितमेव तत् मत्वापि यज्ञशेषं च वापि देवनिवेदितं मांसं कदापि भक्ष्यं न सत्सङ्गमाश्रिते जनैः कस्यापि ताडनं नैव करणीयं कदाचन अपशब्दापमानादिसूक्ष्महिंसापि नैव च संसाकीर्तिधनद्रव्य स्त्रीपुरुषादिकाप्तयोः